नमो नमः मित्राणि भवतां सर्वेषां स्वागतम्। अस्मिन् चलच्चित्रे आगस्ट् मासस्य वार्ताः वयं पश्यामः। अस्माकं दक्षिणवङ्गस्य वार्ता अपि आगता अस्ति, तदपि ज्ञातुं शक्नुमः। आगच्छन्तु सर्वे मिलित्वा पश्यामः। तीर्थहल्ली परिसरे शालासु संस्कृतशिक्षणं। तीर्थहल्ली परिसरे चतुर्षु शालासु संस्कृतशिक्षणम् इति योजनाद्वारा गताभ्याम् द्वाभ्यां वर्षाभ्यां संस्कृतभाषा पाठ्यमाना अस्ति। शालायाः संस्कृतपाठयितॄणां शिक्षिकाणां भाषाज्ञानवृद्ध्यर्थं सम्भाषणशिबिरमेकम् अनिकेतनशाला सालूरु इत्यत्र आयोजितम् आसीत्। अस्य समारोपसमारम्भे शालायाः कार्यदर्शी श्री महाबलेश्वरः मुख्यातिथिः आसीत्। 7 शिक्षिकाः पत्रालय संस्कृतशिक्षण योजनायां भागग्रहणम् अङ्गीकृतवत्यः। बेज्जवल्ली मलेनाडु संयुक्त प्रौढशालायां जून् मासस्य 25तमे दिनाङ्के आयोजिते शिबिरस्य समारोपे शालायाः मुख्य शिक्षिका श्रीमती अर्पिता भगिनी मुख्यातिथिः आसीत्। सर्वाः शिक्षिकाः शिबिरस्य अनुभवम् उक्तवत्यः। उभयत्रापि श्री करम्बल्ली कृष्णशेट्टिः शिबिरचालकः आसीत्। ठाणे लोकसभा सांसदयोः मेलनम्। जून् मासस्य 15 दिनाङ्के कोङ्कणप्रान्तस्य उत्तरदायित्ववन्तः कार्यकर्तारः ठाणे लोकसभा निर्वाचनक्षेत्रस्य नवनिर्वाचितेन सांसदेन श्री नरेशं हस्के महोदयेन मिलित्वा तम् अभिनन्दितवन्तः। जून् मासस्य 21तमे दिनाङ्के उत्तर गोवा लोकसभा क्षेत्रस्य नवनिर्वाचितस्य सांसदस्य श्री श्रीपाद नाईक महोदयस्य मेलनं संसाध्य अभिनन्दनं कृतम्। उभयत्रापि संस्कृतेन शपथग्रहणं करणीयम् इति अनुरोधपूर्वकं निवेदनं कृतम्। एतदवसरे संस्कृतभारत्याः कोङ्कणन्यासस्य प्रतिनिधित्वेन बहवः उपस्थिताः आसन्। संस्कृतभाषायाः संरक्षणस्य प्रचारस्य च उत्तरदायित्वं ममापि अस्ति इति भावः उभाभ्याम् अपि प्रकटितः। गोवायाम् अभिमुखीकरण कार्यशाला। जून् मासस्य 21तमे दिनाङ्के गोवाभियान्त्रिक महाविद्यालये प्राचार्यस्य डॉक्टर कृपाशङ्करस्य नेतृत्वे गोवा विश्वविद्यालयेन सम्बद्धानां 5 आभियान्त्रिक महाविद्यालयानां प्राध्यापकानां कृते भारतीय ज्ञान प्रणाली विषये एकदिवसीया अभिमुखीकरण कार्यशाला आयोजिता। अस्यां कार्यशालायां 12 प्राध्यापकाः उपस्थिताः आसन्। आदिनं भारतीय ज्ञान परम्परा विषये ज्येष्ठेन प्राध्यापकेन श्री डी महादेवन महोदयेन कार्यशालायां 4 सत्रेषु मार्गदर्शनं कृतम्। अस्याः कार्यशालायाः कारणेन शिक्षकेषु आत्मविश्वासः प्रवृद्धः। नूतनविषयं ग्रहीतुं सम्यक् दिशा दत्ता। दक्षिणवङ्गे शिक्षक प्रशिक्षण प्रबोधन वर्गो। जुलै मासस्य 10 दिनाङ्कात् 22 दिनाङ्कं यावत् हालिशहरस्थे श्री निगमानन्द मठे शिक्षक प्रशिक्षण प्रबोधन वर्गौ युगपत् समनुष्ठितौ। शिक्षक प्रशिक्षणस्य उद्घाटने स्वामी व्रजेशानन्द सरस्वती मोहान्त महाराजः सभायाः शुभारम्भं कृतवान्। उद्बोधनानुष्ठाने मुख्यातिथिरूपेण समुपस्थितः आसीत् आचार्यः देवी प्रसाद मिश्रः। राष्ट्रिय तान्त्रिक शिक्षक प्रशिक्षणानुसन्धान संस्थानस्य निर्देशकः। अनुष्ठानेऽस्मिन् दक्षिणवङ्गप्रान्तस्य अध्यक्षः डॉक्टर तन्मय कुमार भट्टाचार्यः अपि समुपस्थितः आसीत्। प्रशिक्षण प्रबोधन वर्गयोः प्रतिभागिनां संख्या 150 आसीत्। अनयोः समापनानुष्ठाने अध्यक्षरूपेण श्री निगमानन्द मठस्य सचिवः श्रीमान् स्वामी विमलानन्द महाराजः उपस्थितः आसीत्। कार्यक्रमेऽस्मिन् मुख्यातिथित्वेन उपस्थाय वर्धमान विश्वविद्यालयस्य कुलपतिः डॉक्टर गौतमचन्द्र महाभागः सभां सम्बोधितवान्। प्रधानवक्ता आसीत्
अखिल भारतीय मंत्री डॉक्टर पी नंदकुमारः वर्गद्वयस्य वर्गाधिकारी आसीत् श्रीमान् अरुण चक्रवर्ती महोदयः। सेलम नगरे क्षेत्रस्तरीयः प्रशिक्षणवर्गः उत्तर तमिलनाडु दक्षिण तमिलनाडु केरलम् इति राज्यत्रय समूहेन क्षेत्रस्तरीयः प्रशिक्षणवर्गः मे मासस्य 21 दिनात् आरभ्य जून मासस्य 1 दिनपर्यन्तं सेलम नगरे सञ्चालितः। एतस्मिन् वर्गे 90 वर्गार्थिनः 50 कार्यकर्तारः च भागम् ऊढवन्तः। एतस्य उद्घाटनसत्रे विद्यालयस्य प्रमुखैः सह अखिल भारतीय महामन्त्री श्री सत्यनारायण भट्टः, अखिल भारतीय सह प्रचार प्रमुखः श्री श्रीरामः च उपस्थाय मार्गदर्शनं कृतवन्तौ। अखिल भारतीय संपर्क प्रमुखः श्री शिरीष देव पूजारी अपि उपस्थितः आसीत्। बसवच महोदयः अपि भाषणं कृतवान्। विशेषतया एकं सत्रं संस्कृत प्रचाराय रचितम् आसीत्, यत्र विभिन्न प्रकारैः कथं प्रचारकार्यं प्रभावयुक्तं भवितुम् अर्हति, कथम् आधुनिक सामाजिक माध्यमानि प्रयुज्य जनान् प्ररोचयितुम् अर्हेम इति चर्चितम्। अन्यस्मिन् कालांशे संस्कृतं विज्ञानं च इति विषयः उपस्थापितः। उत्तर तमिलनाडु प्रान्तस्य प्रबोधनवर्गः उत्तर तमिलनाडु प्रान्तस्य प्रबोधनवर्गः तिरुवल्लूर प्रदेशस्य गुडप्पाके ग्रामे मे मासस्य 11 दिनाङ्कात् 18 दिनाङ्कपर्यन्तं सम्पन्नः। तस्मिन् 20,100 अधिकाः शिक्षार्थिनः समुपस्थिताः आसन्। 30 कार्यकर्तॄणाम् उपस्थितिः कार्यक्रमस्य स्तम्भरूपेण अतिष्ठत्। विद्यालयस्य अध्यक्षः श्रीमान् प्रवीण टाटियः वर्गस्य उद्घाटनं कृतवान्। दक्षिण क्षेत्रमन्त्री श्रीमान् हरीन्द्रः अस्मिन् वर्गे मार्गदर्शकः आसीत्। अखिल भारतीय सह प्रचार प्रमुखः श्रीरामः अस्मिन् वर्गे दिनद्वयम् उपस्थितः आसीत्। बेलगावी नगरे शिबिर समारोपः बेलगावी नगरे सम्भाषण शिबिर समारोप कार्यक्रमः जून मासस्य 28 दिनाङ्के सम्पन्नः। मुख्य वक्तृरूपेण श्री रामचन्द्र भट्ट महोदयः उपस्थितः आसीत्। कार्यक्रमे मुख्यातिथिरूपेण श्री गिरीश ईनामदारः, जनपद संयोजकः श्री मल्लिकार्जुन हलिजोले उपस्थितौ आस्ताम्। समारोपे शिबिरार्थिनः स्वस्य अनुभवं श्रावितवन्तः। अन्ते सर्वे प्रतिभागिनः सांस्कृतिक कार्यक्रम दर्शन सुखम् अन्वभवन्। शिबिरचालनं ऋषिकेश कुलकर्णिना कृतम्। तन्वी इनामदारः सह शिक्षिका आसीत्। ठाणे नगरे संपर्क कार्यशाला जून मासस्य 30 दिनाङ्के कोङ्कण प्रान्तस्य संपर्क कार्यशाला ठाणे नगरे आयोजिता। प्रान्तक्षेत्रयोः 21 जनपद संपर्क प्रमुखाः संयोजकाः च तत्र उपस्थिताः। प्रान्त प्रचार प्रमुखेन श्री महेश परळकरेण दीप प्रज्वालनेन उद्घाटनं कृतम्। प्रास्ताविकेन आरब्धायां कार्यशालायां प्रचार कार्यस्य परिचयं श्री महेश परळकरः कारितवान्। प्रचार संपर्क कार्ययोः परस्पर सम्बन्धः सूक्ष्म भेदः च तेन ज्ञापितः। तदनन्तरं संपर्क विभागस्य आवश्यकता, संपर्क कार्यं, संपर्क सप्ताहस्य उपक्रमः, अधुना पर्यन्तं कृतं संपर्क कार्यं च इत्येतान् विषयान् अधिकृत्य प्रान्त संपर्क प्रमुखेण श्री हरेश आमडेकरेण चर्चा कारिता। प्रान्तमन्त्रिणा श्री नीरज दाण्डेकरेण संपर्क विभाग द्वारा विमर्श विषये करणीयानि कार्याणि, संस्कृत भारत्याः परिचयः च इति विषये मार्गदर्शनं कृतम्। पश्चिम क्षेत्राध्यक्षस्य चन्द्रशेखर वजे महोदयस्य पाथेय भाषणेन आत्मचिन्तनार्थम् उपस्थिताः प्रेरिताः। क्षेत्र संघटन मंत्री श्री विठ्ठल भट्टः, प्रान्त सहमन्त्रिणी श्रीमती श्यामला भट्ट च कार्यक्रमे उपस्थितौ। राजराजेश्वरी नगरे सम्भाषण शिबिरम्
बेङ्गलूरे राजराजेश्वरी नगरे सम्भाषणशिबिरं जून् मासस्य 20तः 29पर्यन्तं प्रवृत्तम्। अस्य समारोपे शिबिरार्थिभिः सांस्कृतिककार्यक्रमाः प्रदर्शिताः। अतिथिरूपेण श्रीमती शारदा शेषाद्री भगिनी आगतवती। अध्यक्षरूपेण प्रतिभा भगिनी आगतवती। 11 महिलाः, 6 पुरुषाः, 6 छात्राः च शिबिरे भागं गृहीतवन्तः। आरती भगिनी शिबिरं चालितवती। बालकेन्द्रशिक्षिका प्रशिक्षणवर्गः संस्कृतभारत्याः अक्षरभवने जून् मासस्य 21-22 दिनाङ्कयोः बालकेन्द्रशिक्षिकाणाम् आवासीयः प्रशिक्षणवर्गः चालितः। कर्णाटक दक्षिणप्रान्तस्य 50 शिक्षकाः बालकेन्द्रप्रशिक्षणं प्राप्तवन्तः। समापित कोविदाः सरलादियोजनासु पाठयन्तः संस्कृतशिक्षिकाः इत्याद्याः सम्भाषणसमर्थाः मातरः प्रशिक्षणार्थं चिताः आसन्। कर्णाटक दक्षिणप्रान्तस्य बालकेन्द्रशिक्षणप्रमुखा शारदा भगिनी वर्गसञ्चालनं कृतवती। प्रान्तसङ्घटनमन्त्री लक्ष्मीनारायणः, प्रान्ताध्यक्षः प.न. शास्त्री, प्रान्तमन्त्री गुरुराव कुलकर्णी, श्रीमती भगिनी चेतना हेगडे, श्वेता तिवारी, स्वातिरेखा इत्यादयः वर्गे मार्गदर्शनम् अकुर्वन्। संस्कृत भारती न्यासानाम् अखिल भारतीय गोष्ठी संस्कृत भारत्याः न्यासानां गोष्ठी अक्षरभवने जून् मासस्य 16-17 दिनाङ्कयोः प्रवृत्ता। संस्कृत भारती सम्बद्धानां 50 अधिकानां न्यासानां न्यासाध्यक्षाः कार्यालय प्रमुखाः च तत्र उपस्थिताः आसन्। गोष्ठ्यां संस्कृत भारत्याः न्याससम्बद्धाः विचाराः चर्चिताः। राष्ट्रीय स्वयंसेवक संघस्य मंगेश बेंडे वर्यः, ज्येष्ठः लेखापरीक्षकः प्रभाकर गुज्जाडीः, अखिल भारतीयाध्यक्षः गोपबंधु मिश्रः, अखिल भारतीय महामंत्री सत्यनारायणः इत्यादयः मार्गदर्शनम् अकुर्वन्। बालकेन्द्रस्य उद्घाटनं। श्रीकृष्ण बालकेन्द्रस्य उद्घाटन समारम्भः संस्कृत भारत्याः अक्षरभवने जून् मासस्य 19 दिनाङ्के प्रवृत्तः। तत्र बेंगलूरु नगरीयः प्रसिद्धः उद्यमी रमेशभाई पटेलः उद्घाटकरूपेण उपस्थितः। संस्कृत भारत्याः प्रकाशन प्रमुखः दत्तात्रेय वज्रहळ्ळिः मुख्यवक्ता आसीत्। श्रीकृष्ण बालकेन्द्रं फेब्रुवरी मासान्तपर्यन्तं प्रतिदिनम् अक्षरभवने चलिष्यति। 300 अधिकाः बालाः विभिन्नासु कक्षासु पठिष्यन्ति। 30 अधिकाः शिक्षिकाः पाठनरताश्च भविष्यन्ति। अक्षरभवने सम्भाषण शिबिरम्। जून् मासस्य 24 दिनाङ्कतः जुलै मासस्य 3 पर्यन्तम् अक्षरभवने शिबिरं चालितम्। विस्तारकः शङ्करः शिबिरचालकः आसीत्। युवराजः सह शिक्षकः आसीत्। शिबिरे 15 अधिकाः जनाः भागं गृहीतवन्तः। समारोपे ई-भारती सम्पदः परियोजना सहायकः सुमन्तवर्यः उद्बोधनं कृतवान्। धन्यवादः। नूतनैः चलच्चित्रैः सह पुनर्मिलामः।